श्रीगणेशाय नमः। अथ श्री धूमावती अष्टोत्तरशतनाम स्तोत्र। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्तावरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्तावरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो। मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं कारागारे रिपुग्रस्ते महोत्पाते महाभये। इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमामहत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं कारागारे रिपुग्रस्ते। महोत्पाते महाभये। इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनम्। कारागारे रिपुग्रस्ते महोत्पाते महाभये। इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमामहत्स्तोत्रं नाम्नामष्टोत्तरात्मकम्। मया ते कथितं देवि शत्रुसङ्घविनाशनं। कारागारे रिपुग्रस्ते महोत्पाते महाभये। इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी। अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता। अट्टाट्टहासनिरता मलिनाम्बरधारिणी। वृद्धा विरूपा विधवा विद्या च विरलद्विजा। प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा। कराली च करालास्या कङ्काली शूर्पधारिणी। काकध्वजरथारूढा केवला कठिना कुहुः। क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी। दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका। विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी। क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी। विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी। चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना। चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी। चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी। कृष्णा कपर्दिनी कुल्ला कृष्णा रूपा क्रियावती। कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला। चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी। शवारूढा शवगता श्मशानस्थानवासिनी। दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी। निर्मांसा च निराकारा धूतहस्ता वरान्विता। कलहा च कलिप्रीता कलिकल्मषनाशिनी। महाकालस्वरूपा च महाकालप्रपूजिता। महादेवप्रिया मेधा महासङ्कटनाशिनी। भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी। भैरवी भुवना भीमा भारती भुवनात्मिका। भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी। त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः। त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी। इति धूमा महत्स्तोत्रं। नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं। कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी। त्रिशक्तिश्च त्रिशूलिनी। इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं। कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कंकाली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णारूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा। त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी। इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं। कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी कृष्णा कपर्दिनी कुल्ला कृष्णा रूपा क्रियावती कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी शवारूढा शवगता श्मशानस्थानवासिनी दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी निर्मांसा च निराकारा धूतहस्ता वरान्विता कलहा च कलिप्रीता कलिकल्मषनाशिनी महाकालस्वरूपा च महाकालप्रपूजिता महादेवप्रिया मेधा महासङ्कटनाशिनी भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी भैरवी भुवना भीमा भारती भुवनात्मिका भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी। त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः। त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी। इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं। कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः। चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु। ईश्वर उवाच। धूमावती धूम्रवर्णा धूम्रपानपरायणा धूम्राक्षमथिनी धन्या धन्यस्थाननिवासिनी। अघोराचारसन्तुष्टा अघोराचारमण्डिता अघोरमन्त्रसम्प्रीता अघोरमन्त्रपूजिता। अट्टाट्टहासनिरता मलिनाम्बरधारिणी वृद्धा विरूपा विधवा विद्या च विरलद्विजा। प्रवृद्धघोणा कुमुखी कुटिला कुटिलेक्षणा कराली च करालास्या कङ्काली शूर्पधारिणी। काकध्वजरथारूढा केवला कठिना कुहुः क्षुत्पिपासार्दिता नित्या ललज्जिह्वा दिगम्बरी। दीर्घोदरी दीर्घरवा दीर्घाङ्गी दीर्घमस्तका विमुक्तकुन्तला कीर्त्या कैलासस्थानवासिनी। क्रूरा कालस्वरूपा च कालचक्रप्रवर्तिनी। विवर्णा चञ्चला दुष्टा दुष्टविध्वंसकारिणी। चण्डी चण्डस्वरूपा च चामुण्डा चण्डनिस्वना। चण्डवेगा चण्डगतिश्चण्डमुण्डविनाशिनी। चाण्डालिनी चित्ररेखा चित्राङ्गी चित्ररूपिणी। कृष्णा कपर्दिनी कुल्ला कृष्णा रूपा क्रियावती। कुम्भस्तनी मदोन्मत्ता मदिरापानविह्वला। चतुर्भुजा ललज्जिह्वा शत्रुसंहारकारिणी। शवारूढा शवगता श्मशानस्थानवासिनी। दुराराध्या दुराचारा दुर्जनप्रीतिदायिनी। निर्मांसा च निराकारा धूतहस्ता वरान्विता। कलहा च कलिप्रीता कलिकल्मषनाशिनी। महाकालस्वरूपा च महाकालप्रपूजिता। महादेवप्रिया मेधा महासङ्कटनाशिनी। भक्तप्रिया भक्तगतिर्भक्तशत्रुविनाशिनी। भैरवी भुवना भीमा भारती भुवनात्मिका। भेरुण्डा भीमनयना त्रिनेत्रा बहुरूपिणी त्रिलोकेशी त्रिकालज्ञा त्रिस्वरूपा त्रयीतनुः त्रिमूर्तिश्च तथा धन्वी त्रिशक्तिश्च त्रिशूलिनी इति धूमा महत्स्तोत्रं नाम्नामष्टोत्तरात्मकं मया ते कथितं देवी शत्रुसङ्घविनाशनं कारागारे रिपुग्रस्ते महोत्पाते महाभये इदं स्तोत्रं पठेन्मर्त्यो मुच्यते सर्वसङ्कटैः। गुह्याद्गुह्यतरं गुह्यं गोपनीयं प्रयत्नतः चतुष्पदार्थदं नृणां सर्वसम्पत्प्रदायकं श्रीधूमावती देव्यार्पणमस्तु।